श्री विष्णु रक्षा स्तोत्रम् अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जंगे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोपप्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जंगे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोपप्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जंगे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु
जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोपप्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोपप्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधक
निर्भयो जायते भूत वेतालग्रहो राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एशान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोपप्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एशान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोपप्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो
माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोप प्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेशं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निभः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोप प्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेशं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसलीमधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः
वाव्यां माधवो वज्री तरुणादित्यसन्निवः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोप प्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निवः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इन्द्रगोप प्रभः पायात् पाशहस्तो पराजित सभायान्तरे देह मव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेषं विधिर्मत अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादो मे जङ्गे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनो पातु शीर्षं दामोदरोऽवतु एवं विन्यश्च चाङ्गेषु जप काले तु साधक निर्भयो जायते भूत वेतालग्रह राक्षसात् पुण्यश्च शेतप्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णु पद्यकिञ्जलकसन्निभः अग्रे यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्पाणिर्नैर्रिक्त्यां ज्वलनप्रभः वाव्यां माधवो वज्री तरुणादित्यसन्निवः एषान्यां पुण्डरीकाक्षः श्रीधरः पटिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्रः अधश्वपद्मनाभो मे सहस्रांशु समप्रभः
सर्वायुध सर्वशक्ति सर्वाज्य सर्वतोमुख इंद्रगोप प्रभः पायात् पाशहस्तो पराजित सभायांतरे देह मव्या दामोदरो हरिः एवं सर्वत्र निश्छिद्रम् नाम 12 पंजरम् प्रविष्टोऽहं न मे किंचित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्दशो जायते नर सर्वेषु निर्हरिर्मन्त्र वर्गेश वेशं विधिर्मत इति श्री विष्णु रक्षा स्तोत्रम् सम्पूर्णम्।